Namaste devotees. Today it is Shukravara of Siddhi Yoga. Along with this, today Ashtami Tithi has also come. So, this Shukravara is very special and powerful. Hence, I am chanting a very powerful Sri Lakshmi mantra told by Lord Shiva himself today. By listening to this powerful mantra with devotion for 108 times each in the morning and evening, poverty will not come in the life of devotee. Success will be obtained easily and quickly. Financial stability will be obtained and all sins will be destroyed. Before listening to the mantra, if you are new to the channel, subscribe the channel, press the nearby bell icon and select all options. Also comment as Om Shri Lakshmiye Namaha. ईश्वरेण कृतं स्तोत्रं प्राणिनां हितकारकं स्तुवन्तु ब्रह्मणाः नित्यं दारिद्र्यं न च बाधते ईश्वरेण कृतं स्तोत्रं प्राणिनां हितकारकं स्तुवन्तु ब्रह्मणाः नित्यं दारिद्र्यं न च बाधते ईश्वरेण कृतं स्तोत्रं प्राणिनां हितकारकं स्तुवन्तु ब्रह्मणाः नित्यं दारिद्र्यं न च बाधते ईश्वरेण कृतं स्तोत्रं प्राणिनां हितकारकं स्तुवन्तु ब्रह्मणाः नित्यं दारिद्र्यं न च बाधते ईश्वरेण कृतं स्तोत्रं प्राणिनां हितकारकं स्तुवन्तु ब्रह्मणाः नित्यं दारिद्र्यं न च बाधते ईश्वरेण कृतं स्तोत्रं प्राणिनां हितकारकं स्तुवन्तु ब्रह्मणाः नित्यं दारिद्र्यं न च बाधते ईश्वरेण कृतं स्तोत्रं प्राणिनां हितकारकं स्तुवन्तु ब्रह्मणाः नित्यं दारिद्र्यं न च बाधते ईश्वरेण कृतं स्तोत्रं प्राणिनां हितकारकं स्तुवन्तु ब्रह्मणाः नित्यं दारिद्र्यं न च बाधते ईश्वरेण कृतं स्तोत्रं प्राणिनां हितकारकं स्तुवन्तु ब्रह्मणाः नित्यं दारिद्र्यं न च बाधते ईश्वरेण कृतं स्तोत्रं प्राणिनां हितकारकं स्तुवन्तु ब्रह्मणाः नित्यं दारिद्र्यं न च बाधते ईश्वरेण कृतं स्तोत्रं प्राणिनां हितकारकं स्तुवन्तु ब्रह्मणाः नित्यं दारिद्र्यं न च बाधते ईश्वरेण कृतं स्तोत्रं प्राणिनां हितकारकं स्तुवन्तु ब्रह्मणाः नित्यं दारिद्र्यं न च बाधते ईश्वरेण कृतं स्तोत्रं प्राणिनां हितकारकं स्तुवन्तु ब्रह्मणाः नित्यं दारिद्र्यं न च बाधते ईश्वरेण कृतं स्तोत्रं प्राणिनां हितकारकं स्तुवन्तु ब्रह्मणाः नित्यं दारिद्र्यं न च बाधते ईश्वरेण कृतं स्तोत्रं प्राणिनां हितकारकं स्तुवन्तु ब्रह्मणाः नित्यं दारिद्र्यं न च बाधते ईश्वरेण कृतं स्तोत्रं प्राणिनां हितकारकं स्तुवन्तु ब्रह्मणाः नित्यं दारिद्र्यं न च बाधते ईश्वरेण कृतं स्तोत्रं प्राणिनां हितकारकं स्तुवन्तु ब्रह्मणाः नित्यं दारिद्र्यं न च बाधते ईश्वरेण कृतं स्तोत्रं प्राणिनां हितकारकं स्तुवन्तु ब्रह्मणाः नित्यं दारिद्र्यं न च बाधते ईश्वरेण कृतं स्तोत्रं प्राणिनां हितकारकं
स्तुवन्तु ब्रह्मणाः नित्यं दारिद्र्यं न च बाधते ईश्वरेण कृतं स्तोत्रं प्राणिनां हितकारकं स्तुवन्तु ब्रह्मणाः नित्यं दारिद्र्यं न च बाधते ईश्वरेण कृतं स्तोत्रं प्राणिनां हितकारकं स्तुवन्तु ब्रह्मणाः नित्यं दारिद्र्यं न च बाधते ईश्वरेण कृतं स्तोत्रं प्राणिनां हितकारकं स्तुवन्तु ब्रह्मणाः नित्यं दारिद्र्यं न च बाधते ईश्वरेण कृतं स्तोत्रं प्राणिनां हितकारकं स्तुवन्तु ब्रह्मणाः नित्यं दारिद्र्यं न च बाधते ईश्वरेण कृतं स्तोत्रं प्राणिनां हितकारकं स्तुवन्तु ब्रह्मणाः नित्यं दारिद्र्यं न च बाधते ईश्वरेण कृतं स्तोत्रं प्राणिनां हितकारकं स्तुवन्तु ब्रह्मणाः नित्यं दारिद्र्यं न च बाधते ईश्वरेण कृतं स्तोत्रं प्राणिनां हितकारकं स्तुवन्तु ब्रह्मणाः नित्यं दारिद्र्यं न च बाधते ईश्वरेण कृतं स्तोत्रं प्राणिनां हितकारकं स्तुवन्तु ब्रह्मणाः नित्यं दारिद्र्यं न च बाधते ईश्वरेण कृतं स्तोत्रं प्राणिनां हितकारकं स्तुवन्तु ब्रह्मणाः नित्यं दारिद्र्यं न च बाधते ईश्वरेण कृतं स्तोत्रं प्राणिनां हितकारकं स्तुवन्तु ब्रह्मणाः नित्यं दारिद्र्यं न च बाधते ईश्वरेण कृतं स्तोत्रं प्राणिनां हितकारकं स्तुवन्तु ब्रह्मणाः नित्यं दारिद्र्यं न च बाधते ईश्वरेण कृतं स्तोत्रं प्राणिनां हितकारकं स्तुवन्तु ब्रह्मणाः नित्यं दारिद्र्यं न च बाधते ईश्वरेण कृतं स्तोत्रं प्राणिनां हितकारकं स्तुवन्तु ब्रह्मणाः नित्यं दारिद्र्यं न च बाधते ईश्वरेण कृतं स्तोत्रं प्राणिनां हितकारकं स्तुवन्तु ब्रह्मणाः नित्यं दारिद्र्यं न च बाधते ईश्वरेण कृतं स्तोत्रं प्राणिनां हितकारकं स्तुवन्तु ब्रह्मणाः नित्यं दारिद्र्यं न च बाधते ईश्वरेण कृतं स्तोत्रं प्राणिनां हितकारकं स्तुवन्तु ब्रह्मणाः नित्यं दारिद्र्यं न च बाधते ईश्वरेण कृतं स्तोत्रं प्राणिनां हितकारकं स्तुवन्तु ब्रह्मणाः नित्यं दारिद्र्यं न च बाधते ईश्वरेण कृतं स्तोत्रं प्राणिनां हितकारकं स्तुवन्तु ब्रह्मणाः नित्यं दारिद्र्यं न च बाधते ईश्वरेण कृतं स्तोत्रं प्राणिनां हितकारकं स्तुवन्तु ब्रह्मणाः नित्यं दारिद्र्यं न च बाधते ईश्वरेण कृतं स्तोत्रं प्राणिनां हितकारकं स्तुवन्तु ब्रह्मणाः नित्यं दारिद्र्यं न च बाधते ईश्वरेण कृतं स्तोत्रं प्राणिनां हितकारकं स्तुवन्तु ब्रह्मणाः नित्यं दारिद्र्यं न च बाधते ईश्वरेण कृतं स्तोत्रं प्राणिनां हितकारकं स्तुवन्तु ब्रह्मणाः नित्यं दारिद्र्यं न च बाधते ईश्वरेण कृतं स्तोत्रं
प्राणिनां हितकारकं स्तुवन्तु ब्रह्मणाः नित्यं दारिद्र्यं न च बाधते ईश्वरेण कृतं स्तोत्रं प्राणिनां हितकारकं स्तुवन्तु ब्रह्मणाः नित्यं दारिद्र्यं न च बाधते ईश्वरेण कृतं स्तोत्रं प्राणिनां हितकारकं स्तुवन्तु ब्रह्मणाः नित्यं दारिद्र्यं न च बाधते ईश्वरेण कृतं स्तोत्रं प्राणिनां हितकारकं स्तुवन्तु ब्रह्मणाः नित्यं दारिद्र्यं न च बाधते ईश्वरेण कृतं स्तोत्रं प्राणिनां हितकारकं स्तुवन्तु ब्रह्मणाः नित्यं दारिद्र्यं न च बाधते ईश्वरेण कृतं स्तोत्रं प्राणिनां हितकारकं स्तुवन्तु ब्रह्मणाः नित्यं दारिद्र्यं न च बाधते ईश्वरेण कृतं स्तोत्रं प्राणिनां हितकारकं स्तुवन्तु ब्रह्मणाः नित्यं दारिद्र्यं न च बाधते ईश्वरेण कृतं स्तोत्रं प्राणिनां हितकारकं स्तुवन्तु ब्रह्मणाः नित्यं दारिद्र्यं न च बाधते ईश्वरेण कृतं स्तोत्रं प्राणिनां हितकारकं स्तुवन्तु ब्रह्मणाः नित्यं दारिद्र्यं न च बाधते ईश्वरेण कृतं स्तोत्रं प्राणिनां हितकारकं स्तुवन्तु ब्रह्मणाः नित्यं दारिद्र्यं न च बाधते ईश्वरेण कृतं स्तोत्रं प्राणिनां हितकारकं स्तुवन्तु ब्रह्मणाः नित्यं दारिद्र्यं न च बाधते ईश्वरेण कृतं स्तोत्रं प्राणिनां हितकारकं स्तुवन्तु ब्रह्मणाः नित्यं दारिद्र्यं न च बाधते ईश्वरेण कृतं स्तोत्रं प्राणिनां हितकारकं स्तुवन्तु ब्रह्मणाः नित्यं दारिद्र्यं न च बाधते ईश्वरेण कृतं स्तोत्रं प्राणिनां हितकारकं स्तुवन्तु ब्रह्मणाः नित्यं दारिद्र्यं न च बाधते ईश्वरेण कृतं स्तोत्रं प्राणिनां हितकारकं स्तुवन्तु ब्रह्मणाः नित्यं दारिद्र्यं न च बाधते ईश्वरेण कृतं स्तोत्रं प्राणिनां हितकारकं स्तुवन्तु ब्रह्मणाः नित्यं दारिद्र्यं न च बाधते ईश्वरेण कृतं स्तोत्रं प्राणिनां हितकारकं स्तुवन्तु ब्रह्मणाः नित्यं दारिद्र्यं न च बाधते ईश्वरेण कृतं स्तोत्रं प्राणिनां हितकारकं स्तुवन्तु ब्रह्मणाः नित्यं दारिद्र्यं न च बाधते ईश्वरेण कृतं स्तोत्रं प्राणिनां हितकारकं स्तुवन्तु ब्रह्मणाः नित्यं दारिद्र्यं न च बाधते ईश्वरेण कृतं स्तोत्रं प्राणिनां हितकारकं स्तुवन्तु ब्रह्मणाः नित्यं दारिद्र्यं न च बाधते ईश्वरेण कृतं स्तोत्रं प्राणिनां हितकारकं स्तुवन्तु ब्रह्मणाः नित्यं दारिद्र्यं न च बाधते ईश्वरेण कृतं स्तोत्रं प्राणिनां हितकारकं स्तुवन्तु ब्रह्मणाः नित्यं दारिद्र्यं न च बाधते ईश्वरेण कृतं स्तोत्रं प्राणिनां हितकारकं स्तुवन्तु ब्रह्मणाः नित्यं दारिद्र्यं न च बाधते
ईश्वरेण कृतं स्तोत्रं प्राणिनां हितकारकं स्तुवन्तु ब्रह्मणाः नित्यं दारिद्र्यं न च बाधते। ईश्वरेण कृतं स्तोत्रं प्राणिनां हितकारकं स्तुवन्तु ब्रह्मणाः नित्यं दारिद्र्यं न च बाधते। ईश्वरेण कृतं स्तोत्रं प्राणिनां हितकारकं स्तुवन्तु ब्रह्मणाः नित्यं दारिद्र्यं न च बाधते। ईश्वरेण कृतं स्तोत्रं प्राणिनां हितकारकं स्तुवन्तु ब्रह्मणाः नित्यं दारिद्र्यं न च बाधते। ईश्वरेण कृतं स्तोत्रं प्राणिनां हितकारकं स्तुवन्तु ब्रह्मणाः नित्यं दारिद्र्यं न च बाधते। ईश्वरेण कृतं स्तोत्रं प्राणिनां हितकारकं स्तुवन्तु ब्रह्मणाः नित्यं दारिद्र्यं न च बाधते। ईश्वरेण कृतं स्तोत्रं प्राणिनां हितकारकं स्तुवन्तु ब्रह्मणाः नित्यं दारिद्र्यं न च बाधते। ईश्वरेण कृतं स्तोत्रं प्राणिनां हितकारकं स्तुवन्तु ब्रह्मणाः नित्यं दारिद्र्यं न च बाधते। ईश्वरेण कृतं स्तोत्रं प्राणिनां हितकारकं स्तुवन्तु ब्रह्मणाः नित्यं दारिद्र्यं न च बाधते। ईश्वरेण कृतं स्तोत्रं प्राणिनां हितकारकं स्तुवन्तु ब्रह्मणाः नित्यं दारिद्र्यं न च बाधते। ईश्वरेण कृतं स्तोत्रं प्राणिनां हितकारकं स्तुवन्तु ब्रह्मणाः नित्यं दारिद्र्यं न च बाधते। ईश्वरेण कृतं स्तोत्रं प्राणिनां हितकारकं स्तुवन्तु ब्रह्मणाः नित्यं दारिद्र्यं न च बाधते। ईश्वरेण कृतं स्तोत्रं प्राणिनां हितकारकं स्तुवन्तु ब्रह्मणाः नित्यं दारिद्र्यं न च बाधते। ईश्वरेण कृतं स्तोत्रं प्राणिनां हितकारकं स्तुवन्तु ब्रह्मणाः नित्यं दारिद्र्यं न च बाधते। ईश्वरेण कृतं स्तोत्रं प्राणिनां हितकारकं स्तुवन्तु ब्रह्मणाः नित्यं दारिद्र्यं न च बाधते। ईश्वरेण कृतं स्तोत्रं प्राणिनां हितकारकं स्तुवन्तु ब्रह्मणाः नित्यं दारिद्र्यं न च बाधते। ईश्वरेण कृतं स्तोत्रं प्राणिनां हितकारकं स्तुवन्तु ब्रह्मणाः नित्यं दारिद्र्यं न च बाधते। ईश्वरेण कृतं स्तोत्रं प्राणिनां हितकारकं स्तुवन्तु ब्रह्मणाः नित्यं दारिद्र्यं न च बाधते। ईश्वरेण कृतं स्तोत्रं प्राणिनां हितकारकं स्तुवन्तु ब्रह्मणाः नित्यं दारिद्र्यं न च बाधते। ईश्वरेण कृतं स्तोत्रं प्राणिनां हितकारकं स्तुवन्तु ब्रह्मणाः नित्यं दारिद्र्यं न च बाधते। ईश्वरेण कृतं स्तोत्रं प्राणिनां हितकारकं स्तुवन्तु ब्रह्मणाः नित्यं दारिद्र्यं न च बाधते। ईश्वरेण कृतं स्तोत्रं प्राणिनां हितकारकं स्तुवन्तु ब्रह्मणाः नित्यं दारिद्र्यं न च बाधते। ईश्वरेण कृतं स्तोत्रं प्राणिनां हितकारकं स्तुवन्तु ब्रह्मणाः नित्यं दारिद्र्यं न च बाधते।
ईश्वरेण कृतं स्तोत्रं प्राणिनां हितकारकं स्तुवन्तु ब्रह्मणाः नित्यं दारिद्र्यं न च बाधते। ईश्वरेण कृतं स्तोत्रं प्राणिनां हितकारकं स्तुवन्तु ब्रह्मणाः नित्यं दारिद्र्यं न च बाधते। ईश्वरेण कृतं स्तोत्रं प्राणिनां हितकारकं स्तुवन्तु ब्रह्मणाः नित्यं दारिद्र्यं न च बाधते। ईश्वरेण कृतं स्तोत्रं प्राणिनां हितकारकं स्तुवन्तु ब्रह्मणाः नित्यं दारिद्र्यं न च बाधते। ईश्वरेण कृतं स्तोत्रं प्राणिनां हितकारकं स्तुवन्तु ब्रह्मणाः नित्यं दारिद्र्यं न च बाधते। ईश्वरेण कृतं स्तोत्रं प्राणिनां हितकारकं स्तुवन्तु ब्रह्मणाः नित्यं दारिद्र्यं न च बाधते। ईश्वरेण कृतं स्तोत्रं प्राणिनां हितकारकं स्तुवन्तु ब्रह्मणाः नित्यं दारिद्र्यं न च बाधते। ईश्वरेण कृतं स्तोत्रं प्राणिनां हितकारकं स्तुवन्तु ब्रह्मणाः नित्यं दारिद्र्यं न च बाधते। ईश्वरेण कृतं स्तोत्रं प्राणिनां हितकारकं स्तुवन्तु ब्रह्मणाः नित्यं दारिद्र्यं न च बाधते। ईश्वरेण कृतं स्तोत्रं प्राणिनां हितकारकं स्तुवन्तु ब्रह्मणाः नित्यं दारिद्र्यं न च बाधते। ईश्वरेण कृतं स्तोत्रं प्राणिनां हितकारकं स्तुवन्तु ब्रह्मणाः नित्यं दारिद्र्यं न च बाधते। ईश्वरेण कृतं स्तोत्रं प्राणिनां हितकारकं स्तुवन्तु ब्रह्मणाः नित्यं दारिद्र्यं न च बाधते। ईश्वरेण कृतं स्तोत्रं प्राणिनां हितकारकं स्तुवन्तु ब्रह्मणाः नित्यं दारिद्र्यं न च बाधते। ईश्वरेण कृतं स्तोत्रं प्राणिनां हितकारकं स्तुवन्तु ब्रह्मणाः नित्यं दारिद्र्यं न च बाधते। ईश्वरेण कृतं स्तोत्रं प्राणिनां हितकारकं स्तुवन्तु ब्रह्मणाः नित्यं दारिद्र्यं न च बाधते। ईश्वरेण कृतं स्तोत्रं प्राणिनां हितकारकं स्तुवन्तु ब्रह्मणाः नित्यं दारिद्र्यं न च बाधते। ईश्वरेण कृतं स्तोत्रं प्राणिनां हितकारकं स्तुवन्तु ब्रह्मणाः नित्यं दारिद्र्यं न च बाधते। ईश्वरेण कृतं स्तोत्रं प्राणिनां हितकारकं स्तुवन्तु ब्रह्मणाः नित्यं दारिद्र्यं न च बाधते। ईश्वरेण कृतं स्तोत्रं प्राणिनां हितकारकं स्तुवन्तु ब्रह्मणाः नित्यं दारिद्र्यं न च बाधते। ईश्वरेण कृतं स्तोत्रं प्राणिनां हितकारकं स्तुवन्तु ब्रह्मणाः नित्यं दारिद्र्यं न च बाधते। ईश्वरेण कृतं स्तोत्रं प्राणिनां हितकारकं स्तुवन्तु ब्रह्मणाः नित्यं दारिद्र्यं न च बाधते।